दशकं 16 श्लोका 7 and 8 सम्मोहनाय मिलिता मदनादयस्ते त्वद्दासिका परिमलैः किल मोहमापुः। सम्मोहनाय मिलिता मदनादयस्ते त्वद्दासिका परिमलैः किल मोहमापुः। दत्तां त्वया च जगृहुस्त्रप सागतावतु रावतु स्त्रप यैव सर्व स्वर्वासि गर्वशमनीं पुनरुर्वशीं ताम्। दत्तां त्वया च जगृहुस्त्रपयैव सर्वा स्वर्वासि गर्वशमनीं पुनरुर्वशीं ताम्। सम्मोहनाय मिलिता मदनादयस्ते त्वद्दासिका परिमलैः किल मोहमापुः। दत्तां त्वया च जगृहुस्त्रपयैव सर्वा स्वर्वासि गर्वशमनीं पुनरुर्वशीं ताम्। दृष्ट्वो शोगे टावतु वावतु दृष्ट्वोर्वशीं तव कथां च निशम्य शक्रः पर्याकुलो जनि भवन् महिमावमर्षात्। दृष्ट्वोर्वशीं तव कथां च निशम्य शक्रः पर्याकुलो जनि भवन् महिमावमर्षात्। एवं प्रशान्त रमणीय तरावतारात् त्वत्तोदिको वरद कृष्ण तनुस्त्वमेव। एवं प्रशान्त रमणीय तरावतारात् त्वत्तोदिको वरद कृष्ण तनुस्त्वमेव। दृष्ट्वोर्वशीं तव कथां च निशम्य शक्रः पर्याकुलो जनि भवन् महिमावमर्षात्। एवं प्रशान्त रमणीय तरावतारात् त्वत्तोदिको वरद कृष्ण तनुस्त्वमेव। सम्मोहनाय मिलिता मदनादयस्ते त्वद्दासिका परिमलैः किल मोहमापुः। दत्तां त्वया च जगृहुस्त्रपयैव सर्वा स्वर्वासि गर्वशमनीं पुनरुर्वशीं ताम्। दृष्ट्वोर्वशीं तव कथां च निशम्य शक्रः पर्याकुलो जनि भवन् महिमावमर्षात्। एवं प्रशान्त रमणीय तरावतारात् त्वत्तोदिको वरद कृष्ण तनुस्त्वमेव।